ಓಂ ಗಣಾನಾಂ ತ್ವಾ ಗಣಪತಿಗುಂ ಹವಾಮಹೇ ಕವಿಂ ಕವೀನಾಮುಪಮಶ್ರವಸ್ತಮಂ ಜ್ಯೇಷ್ಠರಾಜಂ ಬ್ರಹ್ಮಣಾಂ ಬ್ರಹ್ಮಣಸ್ಪತ ಆನಃ ಶೃಣ್ವನ್ನೋತಿಭಿಃ ಸೀದಸಾದನಂ ಓಂ ಶ್ರೀ ಮಹಾಗಣಾಧಿಪತಯೇ ನಮಃ ಓಂ ಶ್ರೀ ಸರಸ್ವತ್ಯೈ ನಮಃ ಓಂ ಶ್ರೀ ವೇದಪುರುಷಾಯ ನಮಃ ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಹರಿ ಓಂ ನಕ್ಷತ್ರಾಣಿವ ಅಪಾಮಾಯತನಂ ಓಂ ನಕ್ಷತ್ರಾಣಿವ ಅಪಾಮಾಯತನಂ ನಕ್ಷತ್ರಾಣಿವ ಅಪಾಮಾಯತನಂ ಆಯತನವಾನ್ ಭವತಿ ಆಯತನವಾನ್ ಭವತಿ ಆಯತನವಾನ್ ಭವತಿ ಯೋ ನಕ್ಷತ್ರಾಣಾಮಾಯತನಂ ವೇದ ಯೋ ನಕ್ಷತ್ರಾಣಾಮಾಯತನಂ ವೇದ ಯೋ ನಕ್ಷತ್ರಾಣಾಮಾಯತನಂ ವೇದ ಆಯತನವಾನ್ ಭವತಿ ಆಯತನವಾನ್ ಭವತಿ ಆಯತನವಾನ್ ಭವತಿ ಆಪೋ ವೈ ನಕ್ಷತ್ರಾಣಾಮಾಯತನಂ ಆಪೋ ವೈ ನಕ್ಷತ್ರಾಣಾಮಾಯತನಂ ಆಪೋ ವೈ ನಕ್ಷತ್ರಾಣಾಮಾಯತನಂ ಆಯತನವಾನ್ ಭವತಿ ಆಯತನವಾನ್ ಭವತಿ ಆಯತನವಾನ್ ಭವತಿ ಯ ಏವಂ ವೇದ ಯ ಏವಂ ವೇದ ಯ ಏವಂ ವೇದ ಯೋಪಾಮಾಯತನಂ ವೇದ ಯೋಪಾಮಾಯತನಂ ವೇದ ಯೋಪಾಮಾಯತನಂ ವೇದ ಆಯತನವಾನ್ ಭವತಿ ಆಯತನವಾನ್ ಭವತಿ ಆಯತನವಾನ್ ಭವತಿ ಪ್ರಾಣಿವ ಅಪಾಮಾಯತನಂ ನಕ್ಷತ್ರಾಣಿವ ಅಪಾಮಾಯತನಂ ನಕ್ಷತ್ರಾಣಿವ ಅಪಾಮಾಯತನಂ ಆಯತನವಾನ್ ಭವತಿ ಆಯತನವಾನ್ ಭವತಿ ಆಯತನವಾನ್ ಭವತಿ ಯೋ ನಕ್ಷತ್ರಾಣಾಮಾಯತನಂ ವೇದ ಯೋ ನಕ್ಷತ್ರಾಣಾಮಾಯತನಂ ವೇದ ಯೋ ನಕ್ಷತ್ರಾಣಾಮಾಯತನಂ ವೇದ ಆಯತನವಾನ್ ಭವತಿ ಆಯತನವಾನ್ ಭವತಿ ಆಯತನವಾನ್ ಭವತಿ ಆಪೋ ವೈ ನಕ್ಷತ್ರಾಣಾಮಾಯತನಂ ಆಪೋ ವೈ ನಕ್ಷತ್ರಾಣಾಮಾಯತನಂ ಆಪೋ ವೈ ನಕ್ಷತ್ರಾಣಾಮಾಯತನಂ ಆಯತನವಾನ್ ಭವತಿ ಆಯತನವಾನ್ ಭವತಿ ಆಯತನವಾನ್ ಭವತಿ ಯ ಏವಂ ವೇದ ಯ ಏವಂ ವೇದ ಯ ಏವಂ ವೇದ ಯೋಪಾಮಾಯತನಂ ವೇದ ಯೋಪಾಮಾಯತನಂ ವೇದ ಯೋಪಾಮಾಯತನಂ ವೇದ ಆಯತನವಾನ್ ಭವತಿ ಆಯತನವಾನ್ ಭವತಿ ಆಯತನವಾನ್ ಭವತಿ ನಕ್ಷತ್ರಾಣಿವ ಅಪಾಮಾಯತನಂ ಆಯತನವಾನ್ ಭವತಿ ಯೋ ನಕ್ಷತ್ರಾಣಾಮಾಯತನಂ ವೇದ ಆಯತನವಾನ್ ಭವತಿ ಆಪೋ ವೈ ನಕ್ಷತ್ರಾಣಾಮಾಯತನಂ ಆಯತನವಾನ್ ಭವತಿ ಯ ಏವಂ ವೇದ ಯೋಪಾಮಾಯತನಂ ವೇದ ಆಯತನವಾನ್ ಭವತಿ ನಕ್ಷತ್ರಾಣಿವ ಅಪಾಮಾಯತನಂ ಆಯತನವಾನ್ ಭವತಿ ಯೋ ನಕ್ಷತ್ರಾಣಾಮಾಯತನಂ ವೇದ
आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति ॐ नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् ॐ पर्जन्यो वा अपामायतनम् पर्जन्यो वा अपामायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति यः पर्जन्यस्यायतनं वेद यः पर्जन्यस्यायतनं वेद यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आपो वै पर्जन्यस्यायतनम् आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति य एवं वेद य एवं वेद य एवं वेद योपामायतनं वेद योपामायतनं वेद योपामायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति पर्जन्यो वा अपामायतनम् पर्जन्यो वा अपामायतनम् पर्जन्यो वा अपामायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति यः पर्जन्यस्यायतनं वेद यः पर्जन्यस्यायतनं वेद यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आपो वै पर्जन्यस्यायतनम् आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति य एवं वेद य एवं वेद य एवं वेद योपामायतनं वेद योपामायतनं वेद योपामायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद
आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति ॐ पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति ॐ संवत्सरो वा अपामायतनम् ॐ संवत्सरो वा अपामायतनम् संवत्सरो वा अपामायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति यः संवत्सरस्यायतनं वेद यः संवत्सरस्यायतनं वेद यः संवत्सरस्यायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आपो वै संवत्सरस्यायतनम् आपो वै संवत्सरस्यायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति य एवं वेद य एवं वेद य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद योऽप्सुनावं प्रतिष्ठितां वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति प्रत्येव तिष्ठति प्रत्येव तिष्ठति ఇప్పుడు ఇక్కడ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే మొదట్లో 3 స్వరములు అంటే సా వరకు అందరూ సాధారణంగా రో వరకు చెప్పిస్తూ ఉంటారు అనుదాత్తాన్ని. ఎట్లాగా సంవత్సరోవ అంటుంటారు. ఆ విధంగా కాకుండా సంవత్సరోవ అని ఆ విధంగా చెప్పాలి ఒకటి. తర్వాత యస్ సంవత్సరం వచ్చేటప్పుడు సామాన్యంగా అందరూ తకారాన్ని పలుకుతూ ఉంటారు. యత్ సంవత్సరం అనుకుంటారు. అట్లాగా యహ సంవత్సర యస్ సంవత్సర అని చెప్పడం ఒకటి. తర్వాత యోప్సునావం దగ్గర మహాప్రాణం ఫా ఉంటుంది. మామూలు యోప్సునావం కాకుండా యోప్సునావం మహాప్రాణాన్ని పలికి మన మంత్రం ప్రారంభిస్తే బాగుంటుంది. సంవత్సరోవ అపామాయతనం సంవత్సరో వా అపామాయతనం సంవత్సరో వా అపామాయతనం ఆయతనవాన్ భవతి ఆయతనవాన్ భవతి ఆయతనవాన్ భవతి యస్ సంవత్సరస్యాయతనం వేద యః సంవత్సరస్యాయతనం వేద యః సంవత్సరస్యాయతనం వేద ఆయతనవాన్ భవతి ఆయతనవాన్ భవతి ఆయతనవాన్ భవతి आपो वै संवत्सरस्यायतनम् आपो वै संवत्सरस्यायतनम् आपो वै संवत्सरस्यायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति य एवं वेद य एवं वेद य एवं वेद यो
योऽप्सुनावं प्रतिष्ठितां वेद योऽप्सुनावं प्रतिष्ठितां वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति प्रत्येव तिष्ठति प्रत्येव तिष्ठति। ॐ संवत्सरो व अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति। संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति। ॐ संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति। हरिः ॐ। योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वैतपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद
आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति ॐ सर्वेश्वराय विद्महे मन्त्ररूपाय धीमहि तन्नो वेदः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः।